शङ्करादिकृतं गजाननस्तोत्रं श्रीगणेशाय नमः देवाऊचुः गजाननाय पूर्णाय साङ्ख्यरूपमयाय ते विदेहेन च सर्वत्र संस्थिताय नमो नमः अमेयाय च हेरम्ब परशुदारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः अनन्तविभवायैव परेषां पररूपिणे शिवपुत्राय देवाय गुहाग्रजाय ते नमः पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः स्वानन्दवासिने तुभ्यं शिवस्य कुलदैवता विश्वादिनां विशेषेण कुलदेवाय ते नमः योगाकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदायते सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिनिकेभ्यश्च मोहदाय नमो नमः लम्बोदराय वैतुभ्यं सर्वोदरगताय च अमायिने च मायाय आधाराय नमो नमः गजः सर्वस्य बीजं यत्तेन जिह्वेन विघ्नपा योगिन्यास्त्वं प्रजानन्ति तदाकारा भवन्ति ते तेन त्वं गजवक्त्रश्च किं स्तुमस्तवं गजानन वेदादयो विकुण्ठाश्च शङ्कराध्याश्च देवपाः शुक्रादयश्च शेषाद्यः स्तोतुं शक्ता भवन्ति नः तथापि संस्कृतोऽसि त्वं स्फूर्त्या त्वद्दर्शनात्मना एवमुक्त्या प्रणीमस्तं गजाननं शिवादयः सतानुवाच प्रीतात्मा भक्तिभावेन सुतोषितः गजाननं वाच भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृणुते चैव ब्रह्मभूतप्रदायकम् ಇತಿ ಶಂಕರಾಧಿಕೃತ ಗಜಾನನ ಸ್ತೋತ್ರ ಸಮಾಪ್ತ ಶಂಕರಾಧಿಕೃತ ಗಜಾನನ ಸ್ತೋತ್ರ ನಿಮಗೆಲ್ಲ ಇಷ್ಟ ಆದ ಪಕ್ಷದಲ್ಲಿ ಲೈಕ್ ಮಾಡಿ ಮತ್ತು ಈ ಚಾನಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿಕೊಳ್ಳಿ ನಿನ್ನೆ ಸ್ವರ್ಣಗೌರಿ ಅಷ್ಟೋತ್ರ ಶತನಾಮ ಕೂಡ ಎಲ್ಲರೂ ನೋಡಿದ್ದೀರಾ ಎಲ್ರಿಗೂ ಧನ್ಯವಾದಗಳು ಗಣೇಶ ಹಬ್ಬದ ಹಾರ್ದಿಕ ಶುಭಾಶಯಗಳು